आदित्यहृदय पारायण। ॐ सूर्याय नमः, आदित्याय नमः, दिनकर कोटिप्रभाकर। ॐ सूर्याय नमः, ॐ सूर्याय नमः, ॐ सूर्याय नमः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्याज्ञतोरणम् उपगम्य ब्रवीद्रामामगस्तो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरा नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेशः तेजस्वी रश्मिभावनः एष देवासुरागणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदः कालो यमः सौम्यः पाम्पतिः। पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुवह्नि प्रजा प्राणारुता कर्तप्रभाकरः। आदित्या सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णा सदृशो भानुः हिरण्यरेता दिवाकरः। हरिद्वर्षा सहस्रार्ची सप्त सप्ति मरीचिमान् तिमिरो मन्मथः शम्भो त्वष्टमार्ताण्डहंशुमान्। हिरण्यगर्भा शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्खशिशिरनाशनः। व्योमनाथस्तमो वेदी ऋग्यजुसामपारगः गणारुष्टिरपां मित्रो विन्ध्यवीति प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गळ सर्वतापनः कवि विश्वो महातेजा रक्त सर्वभवोद्भवः। नक्षत्रग्रहा ताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमहाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्षश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानु अच्युतेशाय सूर्यहादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नाहघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोहविघ्नाय रवये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येन मातृकुष्ठेषु कान्तरेषु भयेषु कीर्तयन् पुरुषः कश्चिन्नावसीदति राघवाम्। पूजयस्त्वो न मेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्तो जगामाचायतागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रयुतात्मवान्। आदित्यं प्रेक्ष्य जप्ताहु परं हर्षमहप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेष्टरुष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदनिरीक्ष्य रामं मुदिता मनः परमं प्रहुष्ट्यमाणः। निशीचरपति संशयं विदित्वा सुरगणामध्यगतो वचस्त्वरेति। ॐ सूर्याय नमः। आदित्याय नमः। दिनकरा कोटिप्रभाकरा। ॐ सूर्याय नमः। ॐ सूर्याय नमः। ॐ सूर्याय नमः। इति श्री आदित्य हृदय पारायण सम्पूर्णम्।